श्री गणेशाय नमः। श्री सूर्य अष्टोत्तर शतनाम स्तोत्रम्। ध्यानम्। ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर् धृतशङ्खचक्रः। वैशम्पायन उवाच शृणुष्व वहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं प्रार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः कवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्या पश्य तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरकरोस्पत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्तः सनातनः। कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्नि सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामधः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं। सुरगणपितृयक्षसेवितं यसुर्निशाचरसिद्धवन्दितं। वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं। सूर्योदये यः सुसमाहितः पठेत् सपुत्रदारान् धनरत्नसञ्चयान्। लभेत जातिस्मरतां नरः सदा। धृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमना समाहितः। विमुच्यते शोकदवाग्निसागराल् लभेत
कामान् मनसा यथेप्सितान्। ध्यानं ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर् धृतशङ्खचक्रः। वैशम्पायन उवाच शृणुष्व वहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं प्रार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्या पश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठामुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरकरोस्त्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्तः सनातनः। कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्नि सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामधः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। न धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं। सुरगणपितृयक्षसेवितं यशुर्निशाचरसिद्धवन्दितं। वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करम्। सूर्योदये यः सुसमाहितः पठेत् स पुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा। धृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमना समाहितः। विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान्।
ध्यानं ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर् धृतशङ्खचक्रः। वैशम्पायन उवाच शृणुष्व वहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम् धौम्येन तु यथा प्रोक्तं प्रार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्य तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठामुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरोस्पत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्धको वह्नि सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामधः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं सुरगणपितृयक्षसेवितं यशुर्निशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं पतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान् ध्यानं
ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर् धृतशङ्खचक्रः। वैशम्पायन उवाच शृणुष्व वहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं प्रार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्य तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरोस्पत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्नि सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामधः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः न धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं सुरगणपितृयक्षसेवितं यशुर्निशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान्।